ॐ श्री गणेशाय नमः। अथ श्री विष्णु विजय स्तोत्रम्। देवाऊचुः नतास्मि विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गतास्मः। नमो नमो मत्स्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे। नमः प्रकुर्मस्त्रनृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते क्षत्रविनाशनाय रामाय रामाय दशाशनाशिने। प्रलम्बहन्त्रे सितिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने। म्लेच्छान्तकायापि च कल्किनान्ने। नमः पुनः क्रोडवपुर्धराय जगद्दितातं च युगे युगे भवान् विभर्ति रूपं त्वसुराभवाय। निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः। यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार। स वै त्वया देवहितार्थमेव निपातितो देवदर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्रह्मेण रूपेण च देवदेव। पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। त्वमेव कालनिहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले। अतो भवानेव च विश्वकारण न ते परं जीवमीश। यत् किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं। न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च वेदनिष्ठं। तयैव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हति विपक्वबुद्धिः। ऋते भवत्पादपरायणं जनं तेनागताश्म शरणं शरण्यं। व्यास उवाच ततो विष्णु प्रसन्नात्मा उवाच त्रिदिवौकसः। तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं। य इदं प्रपठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवात् त्रिषु लोकेषु किञ्चन। गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाश्रवणान्नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महाज्ञानं न भूतं न भविष्यति। देवाऊचुः नतास्मि विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं
यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे। नमः प्रकुर्मस्त्रनृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते क्षत्रविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे सिद्धिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनान्ने। नमः पुनः क्रोडअपुर्धराय जगद्दितातं च युगे युगे भवान् विभर्ति रूपं त्वसुराभवाय। निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः। यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार। स वै त्वया देवहितार्थमेव निपातितो देवदर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्रह्मेण रूपेण च देवदेव। पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। त्वमेव कालनिहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले। अतो भवानेव च विश्वकारण न ते परं जीवं जीवमीश। यत् किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं। न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च वेदनिष्ठं। तयैव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हति विपक्वबुद्धिः। ऋते भवत्पादपरायणं जनं तेनागताश्म शरणं शरण्यं। व्यास उवाच ततो विष्णु प्रसन्नात्मा उवाच त्रिदिवौकसः। तुष्टोऽस्मि देवा भद्रं वो युष्मत् स्तोत्रेण साम्प्रतं। य इदं प्रपठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवात् त्रिषु लोकेषु किञ्चन। गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाश्रवणान् नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। देवाऊचुः नतास्मि विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं। यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे। नमः प्रकुर्मस्त्र
नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते क्षत्रविनाशनाय रामाय रामाय दशाशनाशिने प्रलम्बन्त्रे सिद्धिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनान्ने नमः। पुनः क्रोडयपुरधराय जगद्दितातं च युगे युगे भवान् विभर्ति रूपं त्वसुराभवाय। निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः। यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार। स वै त्वया देवहितार्थमेव निपातितो देवतर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्रह्मेण रूपेण च देवदेव। पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। त्वमेव कालनिहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले। अतो भवानेव च विश्वकारण न ते परं जीवं जीवमीश। यत् किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं। न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च वेदनिष्ठं। तयैव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्य विपक्वबुद्धिः। ऋते भवत्पादपरायणं जनं तेनागताश्म शरणं शरण्यं। व्यास उवाच ततो विष्णु प्रसन्नात्मा उवाच त्रिदिवौकसः। तुष्टोऽस्मि देवा भद्रं वो युष्मत् स्तोत्रेण साम्प्रतं। य इदं प्रपठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवात् त्रिषु लोकेषु किञ्चन। गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाश्रवणान्नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महाज्ञानं न भूतं न भविष्यति। देवाऊचुः न तास्मि विष्णुं जगदादिभूतं। सुरासुरेन्द्रं जगतां प्रपालकं। यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे। नमः प्रकुर्मस्त्रनृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते क्षत्रविनाशनाय रामाय रामाय दशाशनाशिने प्रलम्बन्त्रे सिद्धिवाससे नमो।
नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनान्ये नमः पुनः क्रोडयपुरधराय जगद्दितातं च युगे युगे भवान् विभर्ति रूपं त्वसुराभवाय निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवदर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्रह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालनिहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवं जीवमीश यत् किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च वेदनिष्ठं तयैव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हति विपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागताश्म शरणं शरण्यं व्यास उवाच ततो विष्णु प्रसन्नात्मा उवाच त्रिदिवङ्कसः तुष्टोऽस्मि देवा भद्रं वो यस्मत् स्तोत्रेण साम्प्रतं यदं प्रपठेत् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवात् त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाश्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। देवाऊचुः नतास्मि विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मस्त्रनृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते क्षत्रविनाशनाय रामाय रामाय दशाशनाशिने प्रलम्बहन्त्रे सितिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनान्ये नमः पुनः क्रोडयपुरधराय जगद्दितातं च युगे युगे भवान्
विभर्ति रूपं त्वसुरा भवाय निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवदर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्रह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालनिहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमीश यत् किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च वेदनिष्ठं तयैव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हति विपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागताश्म शरणं शरण्यं व्यास उवाच ततो विष्णु प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो यस्मत्स्तोत्रेण साम्प्रतं यदं प्रपठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवात् त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाश्रवणान् नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति देवाऊचुः न तास्मि विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः नमो नमो मत्स्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मस्त्रनृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमोऽस्तु ते क्षत्रविनाशनाय रामाय दशास्यनाशिने प्रलम्बन्त्रे सितिवाससे नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनान्ने नमः पुनः क्रोडयपुर्धराय जगद्दितातं च युगे युगे भवान् विभर्ति रूपं त्वसुरा भवाय निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान्
संहेलया चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवदर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्रह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालनिहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमीश यत् किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च वेदनिष्ठं तयैव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हति विपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागताश्म शरणं शरण्यं व्यास उवाच ततो विष्णु प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो युष्मत् स्तोत्रेण साम्प्रतं यदं प्रपठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवात् त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाश्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। देवाऊचुः न तास्मि विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणि नमः प्रकुर्मस्त्रनृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते क्षत्रविनाशनाय रामाय दशास्यनाशिने प्रलम्बन्त्रे सितिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनान्ने नमः पुनः क्रोडयपुर्धराय जगद्दितातं च युगे युगे भवान् विभर्ति रूपं त्वसुराभवाय। निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवदर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्रह्मेण रूपेण
च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालनिहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवं जीवमीश यत् किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च वेदनिष्ठं तयैव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्य विपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागताश्म शरणं शरण्यं व्यास उवाच ततो विष्णु प्रसन्नात्मा उवाच त्रिदिवङ्कसः तुष्टोऽस्मि देवा भद्रं वो यस्मत् स्तोत्रेण साम्प्रतं यदं प्रपठेद् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवात् त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाश्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। देवाऊचुः न तास्मि विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणि नमः प्रकुर्मस्त्रनृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते क्षत्रविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बन्त्रे सिद्धिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनान्ने नमः पुनः क्रोडयपुर्धराय जगद्दितातं च युगे युगे भवान् विभर्ति रूपं त्वसुराभवाय। निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवतर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्रह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालनिहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले
अतो भवानेव च विश्वकारण न ते परं जीवमीश यत् किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च वेदनिष्ठं तयैव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हति विपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागताश्म शरणं शरण्यं व्यास उवाच ततो विष्णु प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो यस्मत् स्तोत्रेण साम्प्रतं यदं प्रपठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवात् त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाश्रवणान् नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। देवाऊचुः न तास्मि विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मस्त्रनृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते क्षत्रविनाशनाय रामाय रामाय दशाशनाशिने प्रलम्बन्त्रे सितिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनान्ने नमः पुनः क्रोडअपुर्धराय जगद्दितातं च युगे युगे भवान् विभर्ति रूपं त्वसुराभवाय। निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवदर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्रह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। त्वमेव कालनिहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमीश यत् किञ्च भूतं च भविष्यरूपं
रूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च वेदनिष्ठं तयैव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हति विपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागताश्म शरणं शरण्यं व्यास उवाच ततो विष्णु प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो युष्मत् स्तोत्रेण साम्प्रतं यदं प्रपठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवात् त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाश्रवणान् नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनं अतः परं महाज्ञानं न भूतं न भविष्यति। देवाऊचुः न तास्मि विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मस्त्रनृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते क्षत्रविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बन्त्रे सिद्धिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनान्ने नमः पुनः क्रोडयपुर्धराय जगद्दितातं च युगे युगे भवान् विभर्ति रूपं त्वसुराभवाय। निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवदर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्रह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। त्वमेव कालनिहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवं जीवमीश यत् किञ्च भूतं च भवेष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च वेदनिष्ठं
तय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्य विपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागताश्म शरणं शरण्यं। व्यास उवाच ततो विष्णु प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो युष्मत् स्तोत्रेण साम्प्रतं यदं प्रपठेत् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवात् त्रिषु लोकेषु किञ्चन। गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाश्रवणान् नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। देवाऊचुः न तास्मि विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणि नमः प्रकुर्मस्त्रनृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते क्षत्रविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे सितिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनान्ने नमः पुनः क्रोडयपुर्धराय जगद्दितातं च युगे युगे भवान् विभर्ति रूपं त्वसुराभवाय। निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार। स वै त्वया देवहितार्थमेव निपातितो देवदर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्रह्मेण रूपेण च देवदेव। पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। त्वमेव कालनिहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले। अतो भवानेव च विश्वकारण न ते परं जीवं जीवमीश। यत् किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च वेदनिष्ठं तय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्य विपक्वबुद्धिः ऋते भवत्पादपरायणं जनं
तेनागताश्म शरणं शरण्यं। व्यास उवाच ततो विष्णु प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो यस्मत् स्तोत्रेण साम्प्रतं य इदं प्रपठेत् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवात् त्रिषु लोकेषु किञ्चन। गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाश्रवणान् नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति।